विश्वरूपस्तोत्रं नाम श्रीललितास्थवराजः जगन्मातर, जय देवी परात्परे जय जय कामकलात्मिके जयकारी च वामाक्षी जय कामाक्षी सुन्दरी जयाखिलसुराराध्ये जयकामेशीमानदे जय ब्रह्ममये देवि ब्रह्मात्मकरसात्मिके जय नारायणी परेनन्दिताशेषविष्टपे जय श्रीकण्ठदयिते जय श्रीलितेऽम्बिके जय श्रीविजये देवि विजयश्रीसमृद्धिदे जातस्य जायमानस्य इष्टापूर्तस्य हेतवे नमस्तस्ते त्रिजगताम् पालयित्रै परात्परे कलामुहूर्तकाष्ठाः हर्मासतुःशरदात्मने नमः सहस्रशीर्षायै सहस्रमुखलोचने नमः सहस्रहस्ताब्ज पादपङ्कजशोभिते अणो रणुतरे महतोऽपि महीयसी परात्परतरे मातस्तेजस्तेजीयसामपि अतलन्तु भवेत्पादौ वितलं जानुनी तव रसातलं कटीदेशः कुक्षिस्ते धरणी भवेत् हृदयन्तु भुवर्लोकः स्वस्ते मुखमुदाहृतम् दृशश्चन्द्रार् कदहन दिशस्ते बाहवोऽम्बिके मरतस्तु तवोच्छ्वास वाचस्ते श्रुतयोखिल क्रीडा ते लोकरचना सखा ते चिन्मयः शिवः आहारस्ते सदानन्दो वासस्ते हृदये सताम् दृश्याब्दृश्यस्वरूपाणि रूपाणि भुवनानि ते शिरोरुहा घनास्ते तु तारकाकुसुमानिते धर्माद्याबाहवस्ते स्युरधर्माध्यायुधानि ते यमाश्च करपादारुहस्तथा स्तनौ स्वाहा स्वधाकारौ लोकोज्जीवनकारकौ प्राणायामस्तु तेनास रसनाथे सरस्वती प्रत्याहारास्त्न्द्रियाणि ध्यानम् ते धीस्तु सत्तमा मनस्ते धारणा हृदयं ते समाधिकः महीरुहास्ते गरुहा प्रभातम् वसनं तव भूतं भव्यं भविष्यश्च नित्यम् च तव विग्रह, यज्ञरूपा जगद्धात्री विश्वग्रूपा च पावनी आदौ यातु दयाभूत ससर्जनिखिला प्रजा हृदयास्तापि लोकानामदृश्या मोहनात्मिका नामरूपविभागं च याकरोति स्वलीलया तान्याधिष्ठाय तिष्ठन्ति तेष्वसक्तार्तकामदा नमस्तस्ते महादेव्यै सर्वशक्त्यै नमो नमः यदाज्ञया प्रवर्तन्ते वह्निसूर्येन्दुमारुता भूतानि तस्यै देव्यै न मोन्नमः या ससर्जाधिधातारम् सर्गादावादिभूरिदम् दधार स्वयमेवैका तस्यै देव्यै नमो नमः यथा दृता तु धरणि ययाकाशा यस्यामुदेति सविता तस्यै देव्यै नमो नमः यत्रोदेति जगत्कृत्स्नम् यत्र तिष्ठति निर्भरम् यत्रान्तमेति काले तु नमो नमः नमो नमस्ते रजसे भवायै नमो नमः सात्त्विकसंस्थितायै नमो नमस्ते तमसे हरायै नमो नमो निर्गुणतः शिवायै नमो नमस्ते जगदेकमात्रे नमो नमस्ते जगदेकपित्रे नमो नमस्ते नमस्तेऽखिलरूपतन्त्रे नमो नमस्ते नमस्तेऽखिलयन्त्ररूपे नमो नमो लोकगुरु प्रधाने नमो नमस्ते खिलवाग्विभूत्यै नमोऽस्तु लक्ष्मी जगदेकतुष्ट्यै नमो जगदे नमह श्याम्भवी सर्वशक्त्यै अनादिमध्यान्तमपाञ्च भौतिकम् हव्याग्मनोगम्यमतर्क्यवैभवम् रूपमध्वन्द्वमदृष्टिगोचरम् प्रभावमग्र्यम् कथमम्बवर्ण्यते प्रसीद विश्वेश्वरी विश्ववन्दिते प्रसीदविद्येश्वरी वेदरूपिणी प्रसीद, प्रसीद मायामयी मन्त्रविग्रहे प्रसीद सर्वेश्वरी सर्वरूपिणी इति श्रीब्रह्माण्डमहापुराणे उत्तरभागे ललितोपाख्याने त्रयोदशोऽध्याये विश्वरूपस्तोत्रं नाम श्रीलितास्थवराजः